प्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि वस्त्रोत्तरीया दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्थापिता हेमकुम्भैरङ्गधामेश्वरी दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुराम् मन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरा त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां लक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा कुशोपाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्था जगदीश्वरीं मङ्गलमाङ्गल्ये च विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मी प्रचोदयात् वामं वाममद्य सवितः सवितरद्य सवितर्वामं वामगो सवितरद्याद्य सवितर्वामं वामगो सवितः सवितर्वाममुवो वामगो सवितः सवितर्वाममो वाममुवो वामं वाममुष्वश्व उवामं वाममुष्वः उष्वश्व उभुष्वो दिवे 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 दिवेश्व उभुष्वो दिवे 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 दिवेश्वश्व दिवे दिवे वामं वामं दिवे दिवेश्वश्व दिवे दिवे वामं दिवे दिवे वामं वामं दिवे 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 वाममस्मभ्यमस्मभ्यं वामं दिवे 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 वाममस्मभ्यं दिवे दिव इति दिवे दिवे वाममस्मभ्यमस्मभ्यं वामं वाममस्मभ्यगुं सावीरस्मभ्यं वामं वाममस्मभ्यगुं अस्मभ्यगुं सावीरस्मभ्यमस्मभ्यगुं अस्मभ्यमित्यस्माभ्यं सावीरिति सावी वामस्य वामस्य क्षयस्य वामस्य वामस्य क्षयस्य क्षयस्य हि क्षयस्य देव देव क्षयस्य हि क्षयस्य देव क्षयस्य क्षयस्य देव भूरेर्भूरेर्देव क्षयस्य क्षयस्य देव भूरे श्याम वामभाजो धिया धिया वामभाजस्याम वामभाजस्याम श्याम वामभाजो वामभाजस्याम वामभाज इति वामभाजः श्यामेति श्याम नुकं विष्णोर्विष्णोर्नुकं वीर्याणि वीर्याणि नुकं विष्णोर्विष्णोर्नुकं वीर्याणि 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 नुगं वीर्याणि प्रप्रवीर्याणि नुगं वीर्याणि वीर्याणि प्रप्रवीर्याणि वीर्याणि प्रवोचं वोचं प्रवीर्याणि वीर्याणि प्रवोचं वोचं प्रप्रवोचं यो वोचं प्रप्रवोचं यः यो वोचं वोचं यः पार्थिवानि पार्थिवानि यो वोचं वोचं यः पार्थिवानि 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 यो यः पार्थिवानि विभमे विभमे पार्थिवानि यो यः पार्थिवानि विभमे पार्थिवानि
पार्थिवानि विममे विममे पार्थिवानि पार्थिवानि विममे रजागुंसि रजागुंसि विममे पार्थिवानि पार्थिवानि विममे रजागुंसि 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 विममे विममे रजागुंसि यो यो रजागुंसि विममे विममे रजागुंसि यः मम इति विममे रजागुंसि यो यो रजागुंसि रजागुंसि यो अस्कभायदस्कभायद्यो रजागुंसि रजागुंसि यो अस्कभायद यो अस्कभायदस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थगो सधस्थमुत्तरमस्कभायदुत्तरगो सधस्थम् सधस्तगुं सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणो विचक्रमाणः सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणः सधस्थं विचक्रमाणो विचक्रमाणः सधस्थगुं सधस्थं विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणः सधस्थगुं सधस्थं विचक्रमाणस्त्रेधा सधस्थमिति सधस्थम् विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगाय उरुगायस्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगायः विचक्रमाण इति विचक्रमाणः त्रेधोरुगाय उरुगायस्त्रेधा त्रेधोरुगायो विष्णोर्विष्णोरुगायस्त्रेधा त्रेधोरुगायो विष्णोः उरुगायो विष्णोर्विष्णोरुगाय उरुगायो विष्णोरराटगो रराटं विष्णोरुगाय उरुगायो विष्णोरराटम् उरुगाय इत्युरुगायः रराटगो रराटं विष्णोर्विष्णोरराटमस्य शिरराटं विष्णोर्विष्णोरराटमसि रराटमस्य शिरराटगुं रराटमसि विष्णोर्विष्णोरसि रराटगुं रराटमसि विष्णोः विष्णोर्विष्णोरस्य सि विष्णोः पृष्ठं पृष्ठं विष्णोरस्य सि विष्णोः पृष्ठं विष्णोः पृष्ठं पृष्ठं विष्णोर्विष्णोः पृष्ठमस्य सि पृष्ठं विष्णोः पृष्ठमसि पृष्ठमस्य सि पृष्ठं पृष्ठमसि विष्णोर्विष्णोरसि पृष्ठं पृष्ठमसि विष्णोः विष्णोर्विष्णोरस्य सि विष्णोश्न्यत्रे श्न्यत्रे विष्णोरस्य सि विष्णोश्न्यत्रे